श्रीगुरुभ्यो नमः। हरिः ओम्। तच्छ्रुत्वा राजसिंहस्य वाक्यम् अद्भुतविस्तरम् हृष्टरोमा महातेजा विश्वामित्रोऽभ्यभाषत। सदृशं राजशार्दूला तवैतद्भुवि नान्यथा महावंशप्रसूतस्य वसिष्ठव्यपदेशिनः। यत्तु मे हृद्गतं वाक्यं तस्य कारस्य निश्चयम् कुरुष्व राजशार्दूला भव सत्यप्रतिश्रवाः। अहं नियममातिष्ठे सित्यर्थं पुरुषर्षभा। तस्य विघ्नकरो द्वौ तु राक्षसौ कामरूपिणौ व्रते मे बहुशश्चीर्णे समाप्त्यां राक्षसा विमौ। मारीचश्च सुबाहुश्च वीर्यवन्तौ सुचिक्षितौ समां सरुधिरौघेन वेदितामभ्यवर्षताम्। अवधूते तथा भूते तस्मिन् नियमनिश्चये कृतश्रमो निरुत्साहः तस्माद्देशादपाक्रमे। न च मे क्रोधमुत्सृष्टं बुद्धिर्भवति पार्थिव। तदा भूता हि साचर्या न शापस्तत्र मुच्यते। स्वपुत्रं राजशार्दूला रामं सत्यपराक्रमं काकपक्षधरं शूरं ज्येष्ठं मे दातुमर्हसि। शक्तो ह्येष मया गुप्तो दिव्येन स्वेन तेजसा। राक्षसा ये विकर्तारः तेषामपि विनाशने श्रेयश्चास्मै प्रदास्यामि बहुरूपं न संशयः। त्रयाणामपि लोकानां येन ख्यातिं गमिष्यति। न च तौ राममासाद्य शक्तो स्थातुं कथञ्चन। न च तौ राघवादन्यो हन्तुम् उत्सहते पुमान्। वीर्योत्सिक्तौ हितौ पापौ कालपाशवशङ्गतौ। रामस्य राजशार्दूला न पर्याप्तौ महात्मनः। न च पुत्रकृतस्नेहं कर्तुम् अर्हसि पार्थिव। अहं ते प्रतिजानामि हतौ तौ विद्धि राक्षसौ। अहं वेद्मि महात्मानं रामं सत्यपराक्रमं। वसिष्ठोऽपि महातेजा ये चे मे तपसि स्थिताः। यदि ते धर्मलाभञ्च यशश्च परमं भुवि स्थितम् इच्छसि राजेन्द्र रामं मे दातुमर्हसि। यदि ह्यनुज्ञां काकुत्स्था ददते तव मन्त्रिणः वसिष्ठप्रमुखाः सर्वे ततो रामं विसर्जय। अभिप्रेतम् असंसक्तम् आत्मजं दातुमर्हसि। दशरात्रं हि यज्ञस्य रामं राजीवलोचनं। नात्येति कालो यज्ञस्य यथायं मम राघव। तथा कुरुष्व भद्रन्ते मा च शोके मनः कृताः। इत्येवमुक्त्वा धर्मात्मा धर्मार्धसहितं वचः विरराम महातेजा विश्वामित्रो महामुनिः। स तन्निशम्य राजेन्द्रो विश्वामित्रवचः शुभं। शोकम् अभ्यगमत्तीव्रं व्यशीदत भयान्वितः। इति हृदयमनोविदारणं मुनिवचनं तदतीव शुश्रुवान्। नरपतिरभवन् महान् महात्मा व्यधितमनाः प्रचचाल चासनात्। इत्यार्षे श्रीमद्वाल्मीकीये श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 19 सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। तच्छ्रुत्वा राजशार्दूलो विश्वामित्रस्य भाषितं मुहूर्तमिव निस्संज्ञः संज्ञावानिदमब्रवीत्। ऊनषोडशवर्षो मे रामो राजीवलोचनः। न युद्धयोग्यतामस्य पश्यामि सह राक्षसैः। यमोक्षौहिणी पूर्णा यस्याहं बदिरीश्वरः। अनया संवृतो गत्वा योद्धाहं तैर्निशाचरैः। इमे शूराश्च विक्रान्ता भृत्या मेऽस्त्र विशारदाः। योग्या रक्षोगणैर्योद्धुं न रामं नेतुमर्हसि। अहमेव धनुष्पाणिः गोप्ता समरमूर्धनि। यावत् प्राणान् धरिष्यामि तावत् सोत्स्ये निशाचरैः। निर्विघ्ना व्रतचर्या सा भविष्यति सुरक्षिता। अहं तत्रागमिष्यामि न रामं नेतुमर्हसि। बालो ह्युकृत विद्यश्च न च वेत्ति बलाबलं। न चास्त्रबलसंयुक्तो न च युद्धविशारदः। न चासौ रक्षसां योग्यः
कूटयुद्धाहिते ध्रुवं विप्रयुक्तो हि रामेण मुहूर्तमपि नोत्सहे जीवितुं मुनिशार्दूल न रामं नेतुमर्हसि यदि वा राघवं ब्रह्मन् नेतुमिच्छसि सुव्रता चतुरङ्गसमायुक्तं मया च सहितं नया षष्टिर्वर्षसहस्राणि मम जातस्य कौशिका दुःखेनोत्पादितश्चायं न रामं नेतुमर्हसि चतुर्नामात्मजानां हि प्रीतिः परमिका मम ज्येष्ठं धर्मप्रधानं च न रामं नेतुमर्हसि किं वीर्या राक्षसास्ते च कस्य पुत्राश्च के च ते कथं प्रमाणाः के चैतान् रक्षन्ति मुनिपुङ्गव कथञ्च प्रतिकर्तव्यं तेषां रामेण रक्षसां मम कैर्वा बलैः ब्रह्मन् मया वा कूटयोधिनां सर्वं मे शंस भगवन् कथं तेषां मया रणे स्थातव्यं दुष्टभावानां वीर्योत्सिक्ता हि राक्षसाः तस्य तद्वचनं श्रुत्वा विश्वामित्रोऽभ्यभाषत पौलस्य वंशप्रभवो रावणो नाम राक्षसः स ब्रह्मणा दत्तवरः त्रैलोक्यं बाधते स्पृशं महाबलो महावीर्यो राक्षसैः बहुभिर्वृतः श्रूयते हि महावीर्यो रावणो राक्षसाधिपः साक्षात् वैश्रवणभ्राता पुत्रो विश्रवसो मुनेः यदा स्वयन्न यज्ञस्य विघ्नकर्ता महाबलः तेन संचोदितौ द्वौ तु राक्षसौ सुमहाबलौ मारीचश्च सुबाहुश्च यज्ञविघ्नं करिष्यत इत्युक्तो मुनिना तेन राजोवाच मुनिं तदा न हि शक्तोऽस्मि संग्रामे स्थातुं तस्य दुरात्मनः सत्वं प्रसादं धर्मज्ञ कुरुष्व मम पुत्रके मम चैवाल्पभाग्यस्य दैवतं हि भवान् गुरुः देवदानवगन्धर्वा यक्षाः पन्नगपतगपन्नगाः न शक्ता रावणं सोढुं किं पुनर्मानवा युधि स हि वीर्यवतां वीर्यम् आदत्ते युधिराक्षसः तेन चाहं न शक्तोऽस्मि संयोद्धुं तस्य वा बलैः सबलो वा मुनिश्रेष्ठा सहितो वा ममात्मजैः कथमप्यामरप्रख्यं सङ्ग्रामानाम् अकोविदं बालं मे तनयं ब्रह्मन् नैव दास्यामि पुत्रकम् अध कालोपमौ युद्धे सुतो सुन्दोपसुन्दयोः यज्ञविघ्न करौ ते नैव दास्यामि पुत्रकम् मारीचश्च सुबाहुश्च वीर्यवन्तौ सुशिक्षितौ तयोरन्यतरिण्याहं योद्धास्यां ससुहृद्गणः इति नरपतिजल्पना द्विजेन्द्रं कुशिकसुतं सुमहान् विवेशमन्युः सुहुत इव समिद्धिराजसिक्तः समभवदुज्ज्वलितो महर्निवह्निः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 20 सर्गः एतत्फलं रामचन्द्रार्पणमस्तु। तच्छ्रुत्वा वचनं तस्य स्नेहपर्याकुलाक्षरं समन्युः कौशिको वाक्यं प्रत्युवाच महीपतिं पूर्वमर्धं प्रतिश्रुत्य प्रतिज्ञां हातुमिच्छसि राघवानाम् अयुक्तोऽहं कुलस्यास्य विपर्ययः यदीदन्ते क्षमं राजन् गमिष्यामि यथा गतं मिथ्या प्रतिज्ञः काकुत्सा सुखी भव स बान्धवः तस्य रोषपरीतस्य विश्वामित्रस्य धीमतः चचाल वसुधा कृत्स्ना विवेश च भयं सुरान् त्रस्तरूपं तु विज्ञाय जगत्सर्वं महान् ऋषिः नृपतिं सुब्रतो धीरो वसिष्ठो वाक्यमब्रवीत् इक्ष्वाकूणां कुले जातः साक्षात् धर्म इवापरः धृतिमान् सुव्रतः श्रीमान् न धर्मं हातुमर्हसि त्रिषु लोकेषु विख्यातो धर्मात्मा इति राघव स्वधर्मं प्रतिपद्यस्व नाधर्मं वोढुमर्हसि संसृत्यैवं करिष्यामीत्यकुर्वाणस्य राघव इष्टापूर्तवदो भूयात् तस्माद्रामं न विसर्जय कृतास्त्रम् अकृतास्त्रं वा नैनं सक्ष्यन्ति राक्षसाः गुप्तं कुशिकपुत्रेण ज्वलनेन मृतं यथा एष विग्रहवान् धर्म एष वीर्यवतां वरः एष बुद्ध्याधिको लोके तपसश्च परायणम् एषोऽस्त्रान् विविधान् वेत्ति त्रैलोक्ये सचराचरे
नैनमन्यः पुमान् वेत्ति न च वेत्स्यन्ति केचन न देवा ऋषयः केचित् नासुरा न च राक्षसाः गन्धर्वयक्षप्रवराः स किन्नरमहोरगाः सर्वास्त्राणि कृशाः स्वस्य पुत्राः परमधार्मिका कौशिकाय पुरा दत्ता यदा राज्यं प्रशाससि तेऽपि पुत्राः कृशाः स्वस्य प्रजापतिसुताः नैकरूपा महावीर्या दीप्तिमन्तो महावहाः जया च सुप्रभा चैव दक्षकन्येषु मध्यमे तेषु वा तेऽस्त्रशस्त्राणि 100 परमभास्वरम् 50 सुतान् लेभे जया नाम परान् पुरा वधायासुरसैन्यायाम् अमेयान् कामरूपिणः सुप्रभाजन यच्चापि पुत्रान् 50 पुनः संहारान्नाम दुर्दर्शान् दुराक्रामान् बलीयसः तानि शास्त्राणि वेत्त्येष यथावत् कुशिकात्मजः अपूर्वाणाञ्च जनने शक्तो भूयः स धर्मवित् एवं वीर्यो महातेजा विश्वामित्रो महायशाः न रामगमने राजन् संशयं कर्तुमर्हसि तेषां निग्रहणे शक्तः स्वयं च कुशिकात्मजः तव पुत्रहितार्थाय त्वाम् उपेत्याभिजायते इति मुनिवचनात् प्रसन्नचित्तो रघुवृषभस्तु मुमोद भास्वराङ्गः गमनमभिरुरोच राघवस्य प्रथितयशाः कुशिकात्मजाय बुद्ध्या इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 21 सर्गः एतत्फलं रामचन्द्रार्पणमस्तु। तथा वसिष्ठे ब्रुवति राजा दशरथः सुतं प्रहृष्टवदनो रामम् अजुहाव सलक्ष्मणं कृतस्वस्त्ययनं मात्रा पित्रा दशरथेन च पुरोधसा वसिष्ठेन मङ्गलैरभिमन्त्रितं सपुत्रं मूर्ध्नुपाघ्राय राजा दशरथप्रियं तदौ कुशिकपुत्राय सुप्रीतेनान्तरात्मना ततो वायुः सुखस्पर्शो विरजस्को ववौ दधा विश्वामित्रगतं दृष्ट्वा रामं राजीवलोचनं पुष्पवृष्टिर्महत्यासीत् देवदुन्दुभिनिस्वनैः शङ्खदुन्दुभिनिर्घोषः प्रयाते तु महात्मनि विश्वामित्रो मयावग्रे ततो रामो धनुर्धरः काकपक्षधरो धन्वी तञ्च सौमित्रिरन्वगात् कलापिनौ धनुष्पाणि शोभयानौ दिशो दशा विश्वामित्रं महात्मानं त्रिशीर्षा विवपन्नगौ अनुजग्म तुरक्षुद्रौ पितामहमिवाश्विनौ तथा कुशिकपुत्रं तु धनुष्पाणि स्वलङ्कृतौ बद्धगोधाङ्गुलित्राणौ खड्गवन्तो महाद्युति कुमारौ चारु वपुषौ भ्रातरौ रामलक्ष्मणौ अनुयातौ श्रियादीप्त्या शोभयेताम् अनिन्दितौ स्थाणुं देवमिवां चिन्त्य कुमाराविव पावकीः अत्यर्धयोजनं गत्वा सुरयः सुरव्या दक्षिणे तटे रामेति मधुरं वाणीं विश्वामित्रोऽभ्यभाषत गृहाणवत्ससलिलं मा भूत्कालस्य पर्ययः मन्त्रग्रामं गृहाणत्वं बलाम् अतिबलां तथा न श्रमो न ज्वरो वाते न रूपस्य विपर्ययः न च सुप्तं प्रमत्तं वा दर्शयिष्यन्ति नैऋताः न बाह्वो सदृशो वीर्ये पृथिव्यामस्ति कच्चन त्रिषु लोकेषु वै राम न भवेत् सदृशस्तव न सौभाग्येन दाक्षिण्ये न ज्ञाने बुद्धिविश्चये नोत्तरे प्रतिवक्तव्ये समो लोके तव नघा एतद्विदाद्वये लब्धे भविता नास्ति ते समः बलात्वतिबला चैव सर्वज्ञानस्य मातरौ क्षुत्पिपासेन जात् न ते राम भविष्येते नरोत्तम बलाम् अतिबलां चैव पठतः पथि राघव गृहाण सर्वलोकस्य गुप्तये रघुनन्दन विद्याद्वय मधीयाने यशश्चाप्यतुलं त्वयि पितामहसुते ह्येते विद्ये तेजः समन्विते प्रदातुं तव काकुत्सा सदृशं त्वं हि धार्मिका कामं बहुगुणाः सर्वे
त्यजेतेनात्र संशयः तपसा संहृते चैते बहुरूपे भविष्यतः ततो रामो जलं स्पृष्ट्वा प्रहृष्टव वदनः शुचिः प्रतिजग्राहते विद्ये महर्षेर्भावितात्मनः विद्यासमुदितो रामः सुशुभे भूरिविक्रमः सहस्ररश्मिर्भगवान् सरदीव दिवाकरः गुरुकार्याणि सर्वाणि नियुज्य कुशिकात्मजे ऊषुष्टां रजनीं तत्र सरव्यां ससुखं त्रयः दशरथन् नृपः सूनु सत्तमाभ्यां तृणशयने नुचुरे सहोषिताभ्यां कुशिकसुतवचोनु लालिताभ्यां सुखमिव सा विभभौ विभावरी च इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 22 सर्गः एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। मङ्गलं गोजलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलं सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं शबरीदत्ता फलमूलाभिलाषिने सौलभ्यपरिपूर्णाय सत्वोद्धृक्ताय मङ्गलं हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीराघव नमोऽस्तु ते। आत्मा त्वं क्षितिजामतिः प्राणाः शरीरं गृहं पूजाते विषयोपभोग